सप्तविंशः सर्गः। इत्युक्ता सीतया घोरं राक्षस्यः क्रोधमूर्चिताः काश्चिज्जग्मुस्तदाख्यातुं रावणस्य दुरात्मनः ततः सीतामुपागम्य राक्षस्यो भीमदर्शनाः पुनः परुषमेकार्तम् अनर्थार्थमता ब्रुवन् अद्योदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेत यथा सुखम् सीतां ताभिरनार्याभिर्दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा प्रबुद्धा वाक्यमब्रवीत् आत्मानं कादता नार्या न सीतां भक्षयिष्यत जनकस्य सुतामिष्टां स्नुषां दशरथस्य च। स्वप्नो यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भक्तुरस्य भवाय च एवमुक्ता स्त्रिजटया राक्षस्य क्रोधमूर्छिताः सर्वा एव ब्रुवन् भीता स्त्रिजटां तामिदं वचः कथयस्व त्वया दुष्टः स्वप्नोऽयं कीदृशो निशि तासां श्रुत्वा तु वचनं राक्षसीनामुखोद्गतम् उवाच वचनं काले त्रिजटा स्वप्नसंश्रितं गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां युक्तां वाजीसहस्रेण स्वयमास्ताय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन समागतः स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतपर्वतमास्थिता रामेण सङ्गता सीता भास्करेण प्रभायता राघवश्च पुनः दृष्टः चतुर्दन्तं महागजम् आरूढशैलसङ्काशं चकास सह लक्ष्मणः ततस्तु सूर्यसङ्काशौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्याग्रे ह्याकाशस्तस्य दीदन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्दमाश्रिता दत्तुरङ्कात् समुत्पत्य तत कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिभ्यां परिमार्जति ततस्ताभ्यां कुमाराभ्याम् आस्थित स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः पाण्डुरर्षभयुक्तेन रथो रथेनाष्ट युजा स्वयम् इहोपयात काकुस्तः सीतया सह भार्यया
शुक्लमाल्याम्बरधरो लक्ष्मणेन सह गतः ततोऽन्यत्र मया दृष्टो राम सत्यपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोच्य प्रस्थितपुरुषोत्तमः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया न हि रामो महातेजा शक्यो तेजं जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गपापजनैरिव रावणश्च मया दृष्टो मुण्डस्तैलसमुक्षितः रक्तवासापिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य रावणपतितक्षितौ